अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुख वार्ताः। तृतीयवारं चैम्पियन्स् ट्रॉफी इत्येतां क्रिकेट प्रतियोगितां विजित्य भारतेन रचितः इतिहासः। समग्रे देशे अस्ति उत्सववातावरणम्। राष्ट्रपतिं प्रधानमन्त्रिणं समेत्य विविधाः प्रतिष्ठिताः जनाः भारतीयं दलं शुभकामनाभिः वर्धापितवन्तः। संसदः अर्थसङ्कल्पसत्रस्य द्वितीयः भागः अद्य प्रभृति। 14 संशोधनैः सह नूतनतया वक्फ विधेयकं समेत्य अनेकानि प्रमुखविधेयकानि समुपस्थापयेत् प्रशासनम्। कठुआ जनपदे त्रयाणां जनानां हननप्रकरणमालक्ष्य जम्मूकाश्मीरस्य उपराज्यपालः अन्वीक्षणादेशं प्रकाशितवान्। असौ उक्तवान् दोषिणः शीघ्रमेव विध्यनुसारं दण्डिताः भवेयुः। मार्च मासस्य 5 दिनाङ्कतः लुप्ताः आसन् मृताः। केनडादेशे लिबरल पार्टी इति दलस्य नेता मार्क कार्नी इत्यसौ भवेत् अग्रिमः प्रधानमन्त्री। जस्टिन ट्रूडो इत्यस्य स्थानं स्वीकुर्यात् असौ। संयुक्तराज्य अमेरिका देशेन सह व्यापारयुद्धं भवेत् एतस्मै महत् समाह्वानरूपम्। भारतेन चैम्पियन्स् ट्रॉफी इत्येषा प्रतियोगिता विजिता अस्ति। रोमाञ्चयुतायां निर्णायकस्पर्धायां भारतेन न्यूजीलैण्ड् दलं चतुस्तोभहानौ पराभूतम्। विजयार्थं निर्धारितं 45,200 धावनाङ्कानां लक्ष्यं भारतेन 49 कन्दुकक्षेपचक्रेषु एव अवाप्तम्। भारतस्य विजयक्रमे दलनायकेन रोहित शर्मणा महत्त्वपूर्णा भूमिका निर्व्यूढा। रोहितेन 76 धावनाङ्काः निर्मिताः। श्रेयस अय्यरः च 48 धावनाङ्कान् समर्जयत्। अवधेयं यत् भारतेन तृतीयवारं चैम्पियन्स् ट्रॉफी इत्याख्या क्रिकेट प्रतियोगिता विजिता अस्ति। तत्रैव रोहितस्य दलनायकत्वे भारतस्य द्वितीयं ICC कीर्तिमानम् एतत् अस्ति। इतः पूर्वं भारतेन 2002 वर्षे अथ 2013 वर्षे अपि चैम्पियन्स् ट्रॉफी इत्येतस्य कीर्तिमानम् अर्जितमासीत्। चैम्पियन्स् ट्रॉफी इत्येतस्यां विश्व क्रिकेट प्रतियोगितायां भारतस्य विजयेन अखिले अपि देशे उत्साहपूर्णं वातावरणमस्ति। राष्ट्रपतिपदासीनां द्रौपदी मुर्मु वर्यां, प्रधानमन्त्रिणं नरेन्द्र मोदिनं च समेत्य अनेके मन्त्रिणः नेतारः, प्रत्येकं क्षेत्रस्य प्रतिष्ठिताः जनाः च भारतीयदलाय शुभकामनाः प्रदत्तवन्तः। अवधेयास्पदमस्ति यत् अन्ताराष्ट्रिय क्रिकेट परिषदः प्रतियोगितायां भारतस्य अनवरतम् अयं द्वितीयः विजयः अस्ति। गतवर्षे भारतं 20-20 प्रतियोगितायां विश्वचषकं स्वायत्तीकृतवत् आसीत्। विजयानन्तरं लखनऊ, दिल्ली, चेन्नई, कोलकाता, मुम्बई नगराणि समेत्य अखिले देशे क्रिकेट प्रेमिणः विजयोत्सवम् आचरन्ति। संसदः ऐषमः अर्थसङ्कल्पसत्रस्य द्वितीयं चरणम् अद्य आरभेत। आगामि एप्रिल मासस्य 4 दिनाङ्कं यावत् प्रचाल्यमाने सत्रे प्रशासनं नैकानि विधेयकानि चर्चायै अभ्युपगमनाय च प्रस्तोष्यति। अत्रान्तरे वक्फ संशोधन विधेयकस्य अभ्युपगमनं प्रशासनाय मुख्यं भवेत्। जम्मूकश्मीरस्य कठुआ जनपदे त्रयाणां जनानां निर्ममतया हननं जातमासीत्। एतत् प्रकरणम् आलक्ष्य जम्मूकश्मीरस्य उपराज्यपालः अन्वीक्षणार्थम् आदेशं प्रकाशितवान् अस्ति। उपराज्यपालवर्यः उक्तवान् यत् विधेः अनुसारं दोषिणः शीघ्रमेव दण्डिताः भवेयुः। अवधेयमस्ति यत् ये मृत्युम् उपगताः ते मार्च मासस्य 5 दिनाङ्कतः लुप्ताः आसन्। भारतीय जनता पार्टी इति दलस्य राष्ट्रीय अध्यक्षः जगत्प्रकाश नड्डाः ह्यः स्वीयां त्रिपुरा यात्रायाम् आसीत्। यात्रावधौ असौ भाजपा नेतृत्वयुतस्य प्रशासनस्य द्वितीयकार्यकालस्य 2 वर्षपूर्तौ एकां जनसभां सम्बोधितवान्।
जगत्प्रकाश नड्डा तत्र सबलं प्रतिपादितवान् यत् अस्मदीयाः नीतयः निर्मितिमात्रं यावत् न भवन्ति, अपि तु अस्मदीयनीतयः त्रिपुरायां जनसामान्येभ्यः लाभप्रदाः भवन्ति। भाजपादलीयं प्रशासनं सर्वदा जनसेवार्थं तत्परं भवति। अत एव प्रधानमन्त्री नरेन्द्र मोदी अनवरतं तृतीयवारं भारतस्य प्रधानमन्त्रिपदम् अलङ्कृत्य प्रधानसेवकत्वेन जनसेवां कुर्वन् भवति। प्रशासनमिदं ग्रामीणानां, निर्धनानां, शोषितानां, वंचितानां, पश्चवर्तिनां च अस्ति। सरकार गांव की सरकार है, गरीब की सरकार है, दलित की सरकार है, आदिवासी भाइयों की सरकार है, महिलाओं की सरकार है, युवाओं की सरकार है, किसान की सरकार है, वंचित की सरकार है, शोषित की सरकार है और ये समाज के हर एक पिछड़े वर्ग की चिंता करने वाली सरकार है। वो कमल का निशान, वो भारतीय जनता पार्टी की सरकार है। और इसीलिए मैं आपसे अपील करने आया हूं कि आपका आशीर्वाद एक बार नहीं बारंबार मिलता रहे। उत्तर प्रदेशस्य मेरठ नगरे मुख्यमंत्री योगी आदित्यनाथः मेरठ सहारनपुर मण्डलयोः 61,1200 संख्याकेभ्यः युवभ्यः ऋणं वितीर्णवान्। अस्मिन् अवधौ मुख्यमंत्री योगी आदित्यनाथः उक्तवान् यत् विगतेषु 8 वर्षेषु द्विगुणितेन भद्रप्रशासनेन कृतानां कार्याणां परिणामः अस्ति यत् उत्तरप्रदेशे सुदृढसुरक्षाविधिव्यवस्थाकारणैः प्रदेशे चतुर्दिङ्निवेशः जायते इति। रक्षामंत्री राजनाथ सिंहः रविवासरे बेंगलुरुनगरे भारतीय वायुसैन्यबलस्य एरोस्पेस मेडिसिन संस्थानस्य यात्रां सम्पादितवान्। असौ अन्तरिक्षमनोविज्ञानदृशा उन्नतानुसन्धानकेन्द्रम् उद्घाटयन् वैमानिकप्रौद्योगिकोद्योगसम्बद्धानि समाह्वानानि समाधातुम् अनुसन्धानं विकासं च वर्धयितुम् आहूतवान्। अवधेयास्पदं वर्तते यत् अयं प्रथमः अवसरः यदा कश्चन रक्षामन्त्री अस्य संस्थानस्य यात्रां कृतवान्। रक्षामंत्री संस्थाने उन्नतानुसन्धानकेन्द्रस्य अपि शुभारम्भं कृतवान्। स्वीये संबोधने असौ उक्तवान् यत् रक्षादृष्टिकोणं निध्याय अन्तरिक्षक्षेत्रे भारतं प्रमुखशक्तित्वेन समजायत इति। विदेशमन्त्री डॉक्टर एस जयशंकरः ब्रिटेन देशस्य यात्रावधौ लण्डन नगरे निवसतः भारतीयमूलस्य नागरिकान् सम्मिलितवान्। विदेशमंत्री एक्स इत्याख्ये जनसञ्चारपटले लिखितवान् यत् लण्डननगरे शुभचिन्तकान् अथ लोकहितैषिणः नागरिकान् सम्मिल्य अत्यन्तं प्रसन्नताम् अनुभवामि इति। कनाडा देशस्य लिबरल पार्टी इत्यनेन दलेन स्वकीयः नूतननेतृत्वेन अथ देशस्य अग्रिमप्रधानमन्त्रित्वेन मार्क कार्नी इत्यसौ चितः। केंद्रीय बैंक सेवासु पुरा संलग्नेन कार्नी इत्यनेन एतद्दलीये नेतृत्वे निर्वाचनेषु प्रतिशतं प्रायः 86% विजयः अंकितः। प्रधानमंत्री जाते सति कार्नी इत्यस्य समक्षं सर्वथा बृहत् समाह्वानं संयुक्तराज्यामेरिकीयस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्यस्य नीतीनां सामुख्यं भवेत्। अवधानयोग्यं यत् मार्क कार्नी इत्यसौ पूर्वं बैंक ऑफ इंग्लैंड अथ बैंक ऑफ कनाडा इत्येतयोः गवर्नर पदासीनः आसीत्। अधुना च प्रधानमन्त्रीरूपेण तदीया प्राथमिकता कनाडा देशस्य आर्थिकस्थिरतायाः अन्ताराष्ट्रियकूटनीतेः च दृढीकरणं स्यात्। दिल्ली स्थितस्य जानकी देवी मेमोरियल महाविद्यालयस्य संस्कृत विभागेन अनतिचिरम् एव एकम् अन्ताराष्ट्रियं सम्मेलनं समायोजितम्। 2 दिनात्मकस्य एतस्य सम्मेलनस्य विषयः आसीत् भारतीयवैश्विकस्तरयोः सम्राजः अशोकस्य तदीयधर्मस्य च प्रभावः इति। 2 दिनात्मके एतस्मिन् सम्मेलने आयोजितेषु 8 सत्रेषु बौद्धधर्मविशेषज्ञाः बौद्धधर्मस्य प्रचारे अशोकस्य योगदानम् अवलम्ब्य स्वविचारान् उपस्थापितवन्तः अथ विश्वे शान्तिस्थापनार्थं बौद्धधर्मस्य सिद्धान्तानाम् अनुपालनस्य आवश्यकतां ख्यापितवन्तः। In Sri Lanka, there is in our culture, Ashoka, Samrat Ashoka's Prabhav is there because the son of the Mahinda, son of the Ashokas, Mahinda Thera, went to Sri Lanka with the cultural many people and established the Buddhism in Sri Lanka. Now every year there are a big
function, festival, we are calling it the Poson Mahotsava. Instead of the celebrating the Mahinda Thera and Asoka's culture. एतस्याः संगोष्ठ्याः अन्तिमे दिवसे श्रीलङ्कादेशस्य केलानिया विश्वविद्यालयस्य जानकीदेवी महाविद्यालयस्य च मिथः एकः अनुबन्धः अपि हस्ताक्षरितं गतः। अनेन उभयोर्देशानां संस्कृतच्छात्राः अवश्यं लाभान्विताः भवेयुः इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।